विज्ञापनमवधानेन श्रूयताम् अस्य श्रीमद्भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य पुरुषोत्तमस्य जगत्कुटुम्बिनः जगद्रक्षणार्थमवतीर्णस्य श्रीमहालक्ष्मी गोदा समेतस्य श्रीज्वालोग्रगण्डभैरुण्ड योगानन्द लक्ष्मीनारसिंहस्वामिनः दिव्य परिपूर्णानुग्रहेण एतेषाम् भगवद्भक्तानाम् अखण्डायुरारोग्य सकलैश्वर्याभिवृद्ध्यर्थम् विश्वशान्त्यर्थम् लोककल्याणार्थम् सर्वसम्पत्समृद्ध्यर्थम् सङ्कल्पित नवाह्निक एककुण्डात्मक वार्षिक ब्रह्मोत्सवाख्यकर्म कर्तुम् योग्यता सिद्धिरस्ति अनुगृह्णन्तु भवन्तः योग्यता सिद्धिरस्तु गृहीतः श्वासने उपविश्य मर्चो विहवेश्वस्तु भयम् द्वेन्धानास्तनुवम् भुषेमास्मै प्रजयामादनोभिरमारधामद्विषते सोमराजन्ने प्रतिनुदन् पुरस्तादभ्यो गोपा परिमुख्यञ्चोयन्तु निगुतः पुनस्ते महिषान् चित्तम् प्रबुधा विनेशते धातॄणाम् भुवनस्य यस्पतिर्देव सुवितारमधिनातिशाहो यज्ञमश्विनो भा बृहस्पतिर्देवाः पान्तु यजमानन्यर्धात् यजानो महिषः शर्मयगोसदस्मिन् पुरुक्षो प्रजाये हर्यश्वमृडयेन्द्रमानो रीरिषो मापराधाः सपत्ना अपदे भवन्विन्द्राग्निभ्यामवबाधामहेतादित्या उपरिस्पृशम् नो ग्रन्थेत्तारमधिराजमक्रन्मे वाञ्छमिन्द्रममतो हवामहे योगोजिद्धनजिदस्वदित्यः तन्नो यज्ञम् विहवेदुषस्वास्य कुर्मो हरिवो मेदिनम् त्वा देवीम् वाचमजनयन्द्रदेवास्ताप्तिशिस्वरूपाः पशवो वदन्ति मानो मन्त्रेशमोर्जम् दुहानाधेनुर्वागस्मानुपसुष्टुतैतु अयम् मुहूर्तस्य मुहूर्तोऽस्तु भादीनाम् गुरुम् पूर्वमिन्दिराम् गृहमेधिलो पाञ्चरात्र प्रवर्तारम् वन्दे नारायणम् प्रभुम् विश्वक्सेनम् दधातार्क्ष्यम् भरद्वाजम् कपिञ्जलम् वसिष्ठादिमुनीन् वन्दे पाञ्चरात्र प्रवर्तकाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये यद्विरदवक्त्राद्याः पारिषद्याः परश्वतौ निघ्नन्ति सततम् विश्वक्सेनम् तमाश्रये लग्नम् सुदिनम् तदेव ताराबलम् चन्द्रबलम् तदेव बलम् दैवबलम् तदेव लक्ष्मीपदे तेऽङ्घ्रियुगम् स्मरामि योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानेतर्मधर्मवा सकलकल्याणभाजनम् यत्र जायते समदम् नित्यम् व्रजामि शरणम् हरिम् सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलो येषाम् हृदिस्थो भगवान् मङ्गलाय तनो हरिस्तेषाम् जयस्तेषाम् कुतस्तेषाम् पराभवः येषामिन्द्रेवरस्यामोर्दयस्थो जनार्दनः धामपहर्तारौ दातारौ सर्वसम्पदा भोगाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम् श्रीलक्ष्मीनारायणाभ्याम् नमः श्रीसीतारामाभ्याम् नमः श्रीमहालक्ष्मी गोदा समेतस्य श्री नृसिंह परब्रह्मणे नमः श्रीमदनन्दगरुड विश्वक्सेनाधिभक्त परिवारेभ्यो नमः द्वारपालकेभ्यो नमः श्रीकेशवादि चतुर्विंशतिमूर्तिभ्यो नमः पराङ्कुश परकालयामुनयतिवराधि पूर्वाचार्येभ्यो नमः सर्वेभ्यः श्रीवैष्णवेभ्यो महाभागवतेभ्यो नमः नमस्कारम् कुर्यात् आचार्यः दर्भेश्वासेनो दर्भान् धारयमानः पवित्रपाणिः प्राणानायम्या ॐ पृथिव्याः मोरो पृष्ठऋषिः श्रीकूर्मो देवता सुबलम् छन्दः आसने विनियोगः अनन्तासनाय नमः परब्रह्म ऋषिः
आत्मा देवता दैवे गायत्री छन्दः प्राणायामे विनियोगः ओम शुभाभ्युदयार्थं च शुभे शोभने मंगले मुहूर्ते अत्र पृथिव्यां जम्बूद्वीपे भरतवर्षे भरतखण्डे शकाब्दे मेरोर्दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे श्रीकृष्णागोदावरयोर्मध्यदेशे शोभनदेवालये श्रीयादाद्रिक्षेत्रे आस्थानमण्डपे समस्त देवता भगवद्भागवत आचार्य सन्निधौ अद्य ब्रह्मणः द्वितीयपरार्धे श्री श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री प्रभवादिषष्टि संवत्सराणां मध्ये स्वस्ति श्री शोभकृत् नाम संवत्सरे उत्तरायणे शिशिर ऋतौ फाल्गुनमासे शुक्लपक्षे अद्य प्रतिपद्यां शुभतिथौ वासरः इन्दुवासरे शुभवासरे शुभनक्षत्रे उत्तराभाद्रा नक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषविशिष्टायाम् अस्यां शुभतिथौ अस्य श्रीमद्भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य पुरुषोत्तमस्य जगत्कुटुम्बिनः जगद्रक्षणार्थमविनय अवतीर्णस्य श्रीमहालक्ष्मी गोदा समेतस्य श्रीज्वालोग्रगण्डभैरण्ड योगानन्दलक्ष्मी नारसिंहस्वामिनः दिव्य परिपूर्ण अनुग्रहेण विश्वशान्त्यर्थं लोककल्याणार्थं सर्वसम्पत्समृद्ध्यं च संकल्पिता नवाह्निक एककुण्डात्मका वार्षिक ब्रह्मोत्सव कर्मणः पूर्वाङ्गौ स्वस्तिवाचन पूर्वक रक्षाबन्धन महोत्सव कर्म करिष्यमानः तदादौ द्रव्यशुद्ध्यर्थं वासुदेव पुण्याहवाचनं करिष्ये तदंग निर्विघ्नेन परिसमाप्त्यर्थं श्री विश्वक्सेन आराधनं करिष्ये एतत् कर्म श्रीपाञ्चरात्र शास्त्र दिव्यागमोक्त प्रकारेण संभावित नियमेन संभावित द्रव्येण यथा ज्ञानः करिष्यमाणानुग्रहात् करिष्यमानः कुण्डमण्डप यागोपकरणादि समस्त द्रव्य शुद्ध्यर्थं च वासुदेव पुण्याहवाचनं करिष्ये तदंग निर्विघ्नेन परिसमाप्त्यर्थं श्री विश्वक्सेन आराधनं च करिष्ये तदंग पात्रासादनं च करिष्ये ओम शन्नो देवेरभिष्टाय आपो भवन्तु पीतये श्री अर्घ्यरूपिण्ये नमः इत्यर्घ्यम् ओम गंगायै पितृप्रियकरायै पाद्यरूपिण्ये नमः इति पाद्यम् ओम सरस्वत्यै अमृतरूपिण्ये आचमनीयात्मन्ये नमः इत्याचमनीयम् ओम वरुणाय स्नानीयात्मन्ये नमः इति स्नानीयम् ओम शान्त्यै शुद्धोदकरूपिण्ये नमः इति शुद्धोदकम् परिकल्पयामि वैकुण्ठात् विरजानद्यै नमः आगच्छागच्छेति विरजानदीमावाह्या अष्टाक्षरिया सप्तवारमभिमन्त्रया अर्घ्यादिपात्रेषु किञ्चित् जलं निक्षिप्य शेषजलेन अस्त्रमन्त्रेण पूजापकरणानि प्रोक्षयेत् ओम तुम्हो घल्टायै नमः ओम धूम धूमोगिराय नमः धूमपात्र ओम रं जगज्योतिरूपाय नमः सदीपं दीपपात्रं च भावाख्या धूपदीपै अभ्यर्चयेत् ओम धूपमाघ्रापयामि दीपं सन्दर्शयामि
गजाश्वमुखसेवितः प्रसंसवदनश्चान्द्रप्रभाकरसमप्रभा नेत्रबाणरसेकेश विश्वरक्षापरायणः भगो हवे हवे स्वभगोऽसो रवीन्द्रो हुवेन शक्रम् पुरुहूतमिन्द्रज्ञ स्वस्ति नो भगवाधात्मिन्द्रः नागेति मन्त्रेण प्रागुतवग्रान्तार्चन्द्यावानवाभिपृथिवे सध्यै येषाम् ब्रह्माण्डसामानि विप्रा विश्वग्नयन्ति वनीनोनि शाखाः फलनीरिति नारिकेलफलम् विन्यस्य ॐ या फलनीर्या फला पुष्पायाश्च पुष्पिणी बृहस्पति प्रसोदास्तानो मन्थन्द्वमोहसः तस्मिन् कुम्भस्थजलौ शोषयामि दाहयामि शोषयामि दाहयामि प्लावयामि सुरभे नमः ॐ ब्रह्ममाधारशक्त्यै नमः ॐ गुणगाराय नमः ॐ भावनन्दाय नमः ॐ धनधरण्ये नमः ॐ धनधर्माय नमः ॐ ज्ञानाय नमः ॐ वैराग्याय नमः ॐ महिमैश्वर्याय नमः ॐ भद्रमाय नमः ॐ ब्रह्मज्ञानाय नमः ॐ वैराग्याय नात्माचुद्धे वरपालनः धर्मो वागेश्वरो देव एकार्णवशयस्तथा देव कुर्मपादायः नारसिंहोऽस्तु शुद्धये अमृताहरणश्चापि श्रीर्विद्धये पारिजाते भगवान् निक्रोध क्षेनस्तदा एकशृङ्गधरश्चास्तु वामनश्चास्तु शुद्धये त्रिविक्रमोदरश्रेवः वेदविख्यास्तु शुद्धये रामोधरधरश्चास्तु दुष्टश्चास्तु शुद्धये शुद्धयेस्तु सदा कल्कि सर्वदोषक्षयकरः शुद्धयेस्तु सदा देवपादावशैलपुरुः शुद्धये सन्तु सर्वेषात् शिवाय मुक्तिमूर्तिभ्याम् अविज्ञायत कर्मणाम् भद्राणास्थानानामपि सर्वदा वेदशास्त्रागमादेन प्रजानाविष्टसम्पदाम् मनोरोग्यमेधानाम् धनधान्यादिसम्पदाम् राज्याजनपदस्याभिवेदवानस्य मण्डलाम् पञ्चकालविशुद्धानाम् वैष्णवानाम् तमस्विनाम् सत्यमेवैवञ्चास्तु शान्तिरस्तु पुनः पुनः अविघ्नमनिषच्चास्तु दीर्घराविष्णवस्तु वै समाहितवरश्चास्तु सम्पदश्चोत्तरोत्तरम् वैष्णवाः भगवद्भक्ताः उत्सवाहितदेशः पूर्वाङ्गभूतम् शुद्धिपुण्यावाचनाख्येन कर्मणः स्वस्ति भवन्तो ब्रुवन्तु कर्मणोऽस्तु ॐ यत्पुण्यन्नक्षत्रम् यावत् यत्र सूर्यो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्ड नायकस्य देवदेवस्य जगत्कुटुम्बिनः जगत्रक्षणार्थम् लीलयावतीर्णस्य यादाध्रिनादस्य पञ्चात्मकस्वरूपस्य यादृशितपोबलक्षेत्रस्य भक्तजनहृदयस्य आत्रत्राणपराजनस्य यादाध्रिनादस्य नवान्निक एकगुण्डात्मक वार्षिक ब्रह्मोत्सवाङ्गत्वेन पूर्वाङ्गभूतम् शुद्धिपुण्यावाचनाख्येन कर्मणः स्वस्ति भवन्तो ब्रुवन्तो स्वस्ति इन्द्रो वृद्धश्रवा श्रीमदखिलाण्डकोटि ब्रह्माण्ड नायकस्य देवदेवस्य जगत्कुटुम्बिनः जगद्रक्षणार्थम् लीलयावतीर्णस्य श्रीमन्नारायण चतुर्धावतार कृते यादाध्रिनादस्य श्रीलक्ष्मीनारायणस्य चतुर्धावतारस्य कलौ यादाध्रिनादस्य पंचभूतात्मकस्य पंचबालजनकस्य षट्चक्रहृदि सम्पूजितस्य सद्भ्यः सत्यमृतदापायम् क्षुतिजन्मानश्रुतयः पावकाः श्रुतिर्विद्धश्रुतिः कवेः विदग्धे सुदयस्तव शुक्राभ्यानन्दयेरते ज्योतिगोष्यर्चयः ॐ भद्रार्णेभ्यं दयादेवा करवावहै
तेजस्विनावतीतमस्तु मा विद्विषावहै सहना भवतु सहनौ भुनक्तु तेजस्विनावतीतमस्तु मा विद्विषावहै ओम दीप प्रज्वलनं कुर्यात् उत्तीप्यस्वजातवेदो भग्नं भजनममा भजो सर्वज्ञमावः जीवनं च दिशो दिशो ज्योतिष्मतिं त्वा साधयामि ज्योतिर्विदं त्वा साधयामि ज्योतिष्मतीं त्वा साधयामि ज्योतिष्कृतं त्वा साधयामि ज्योतिर्विदं त्वा साधयामि भास्वतीं त्वा साधयामि ज्वलन्तीं त्वा साधयामि मल्मलाभवं तीं त्वा साधयामि दीप्यमानां त्वा साधयामि रोचमानां त्वा साधयामि विदस्रां त्वा साधयामि बृहद्योतिरं त्वा साधयामि बोधयं तीं त्वा साधयामि जाग्रतीं त्वा साधयामि उद्वेप्यस्वजातवेदो भग्नं निरलिं मम पशोगुष्ठवक्यमावः जीवनं च दिशो दिशा दीपराजाय नमः एते गन्धाक्षरपुष्पधूपदे पूत्तरयाभरणाद्यलङ्कारा सर्वोपचारात् मूर्धायां शिखराधर महापुरुष मार्जयताभ्यः श्रीवैष्णवेभ्यः नानागोत्रेभ्यः नानानामेभ्यः स्वासुदेव्याः मन्त्रजपदक्षिणयजमानस्य मनसोत्साहपरिमितहिरण्यं तुभ्यमहं सम्प्रददे पुण्याः वासनजलेन सर्वसंभारादीं च सम्प्रोक्ष्य पश्यति पौत्रं प्रप्रजया योजेन एवं वेद श्रेष्ठानि श्रेष्ठानि द्रव्याणि द्रव्याणि देहि चित्तिं दक्षस्य सुभगत्वमस्मि सुभगत्वमिति सुभगात्वम् अस्मेत्यस्ते हव्यं समया समयाति अतियाति यातीति याति ओम स्वस्ति ओम अनाधृष्टावरस्तादग्नेराधे बच्च आयुर्मेदाः पुत्रवादे दक्षिणदगिन्द्रस्याधे पत्ये प्रजां मेदाः सुषदापश्चाद्देवस्यासि विदुराधे पत्ये चक्षुरमेधा आश्रोतिरुत्तरतो धातुराधे पत्ये रागस्पोषं मेदाः विधृतिरुपरिष्टात्र हस्पदेराधे पत्योजो मेधा विश्वाभ्योमानाष्ट्राभ्यस्पाहि मनोरश्वासे कश्यपस्य त्रिगायुषम् जपदग्ने स्त्रिगायुषम् यद्देवानान्त्रिगायुषम् तन्मे अस्तु त्रिगायुषम् येन धाता बृहस्पतिरिन्द्रस्य जायुषे पावतु तेन देववामि ब्रह्माणा जीवाता वे जीवानाय दीर्घायुत्वाय बलाय वर्चासे सुप्रजास्त्वाय जासा अथो जीव शरदः शतम् ओम भवजत भानाद संजोः अग्निस्त्रेणुत्रिधातोऽन्याक्षेदविदथा कपिः सत्रे घोरेकादशागो जिहाम् यक्षच्च विप्रजच्छदा विप्रोधोतः परिष्कृतः न बन्धा बन्धके सभे इन्द्राविष्टो दृगम्भता मीनाय आमयुमाय नरसिंहमाय कुरलाय तानार नमुमाय कर्कियाम इन्नम कार्वन्नने आयुष्येन्द्रिये प्रतिष्ठते
तथास्तु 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 शीघ्रमेव पुनर्दर्शन प्राप्तिरस्तु शुभम् आशिषस्तु यजमानस्य माः हेलो